देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितो नित्यं तं शक्तित्रयात्मकः तां योगिरोऽध्यायति नित्यं तं ब्रह्मस्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरो घनादेः पूर्वमुच्चार्य वर्णादेः तदनन्तरम् अनुस्मारं परतरः अर्धेऽर्थदत्तं कालेन दत्तं एतत्त्वमनुस्वरूपं विकारपूर्वरूपं अकारोमन्तिमरूपं अनुस्वारन्त्यरूपं विद्युरुत्तररूपं नादसन्धानं सन्धिता सन्धिः शैषा देशविद्या गणकर्षि विद्युद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः ॐ गं गणपतये नमः ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुरस्रं पाशमुखदधारिणं रजतवरदमस्तै विद्राणां नमस्कृत्य रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धानं नित्याङ्गं रक्तवस्त्रैस्फुटं भक्तानि कपिनं देवं जगत्कारणमुचितम् आविर्भूतं च दुःखादो प्रकृते पुष्टात्परम् एवं च नित्यं संयोगी योगिनां परः ॐ नमो रामपतये नमो गणपतये नमः प्रमदपतये नमस्ते हस्तलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतदर्वशेषं ज्योतिते सब्रह्मभूताय कल्पते सर्वविघ्नैः बाधते तत्सर्वसुखमेधते सबच महापापमुच्यते